देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवागुंसस्तनोभिः यसेमदेवैतं यदायोः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तादक्षारिष्टनेमिः स्वस्ति नार्बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः। अपारगणपते त्वमेव प्रत्यक्षं दक्षमसि त्वमेव केवलं दत्तासि त्वमेव केवलं दत्तासि त्वमेव केवलतारम् अवश्रोतारम् अवदातारम् अवाधातारम् अवानुतारमवशिष्यम् पश्चात्ता तव पुरस्तात्ता तवोत्तरत्ता तव सर्वनेत्रं सर्वसिद्धानं सर्वसिद्धानं सर्वज्ञानं महाकालानं महापुराणं वेदंगानं लंबचक्रानं मत्स्यग्रीवानं महावीरानं महोत्कटानं महावीरानं मंत्रिदेवान् मंगलवाय नमः प्रभनाथाय नमः प्रार्थनां समादानं वेदकप्रियानं सुतमदेनं मतपदेनं कांतपदेनं कामिनेनं कपितकलप्रियानं ब्रह्मचार्यं ब्रह्मरूपिणं ब्रह्मविदेवं ब्रह्मोदितानं विष्णुवे नमः विष्णुप्रियानं भक्तदेवतानं చెప్పండి ఆయుః ఆరోగ్యత సిద్ధ్యర్థం అఖండ మేధో సంపత్తి ప్రసాద సిద్ధ్యర్థం అఖండ జ్ఞాపక శక్తి ప్రసాద సిద్ధ్యర్థం అఖండ విద్యా కటాక్ష ప్రసాద సిద్ధ్యర్థం సద్బుద్ధి సత్ప్రవర్తన ప్రాప్త్యర్థం परीक्षायां उन्नता उत्तीर्णता सिद्ध्यर्थम उन्नता विद्या प्रसाद सिद्ध्यर्थम श्रीमन् सरस्वती देवता अर्चनाख्यं कर्म करिष्ये। यर्वाहं पद्मनिधयाय यर्वाहं पद्माक्षय यर्वाहं पद्मवक्त्राय यर्वाहं ईश्वराय नमः पुस्तककृते नमः ज्ञानमुद्राय नमः ब्रह्माय नमः पराय नमः कामरूपाय नमः महाविद्याय नमः महापातकराशिन्ये नमः महाश्रियाय नमः मालिन्ये नमः महाभोगाय नमः महाअद्भुताय नमः महाभागाय नमः महोत्साहाय नमः दिव्य नमः सुरवन्दिताय नमः विश्वाय नमः विद्यन्मानाय नमः वैष्णव्ये नमः चन्द्रिकाय नमः चन्द्रवदनाय नमः चन्द्रलेखनभूषिताय नमः सावित्र्ये नमः सुरसाय नमः देव्ये नमः दिव्यालङ्कार भूषिताय नमः देवाग्देव्ये नमः वसुधाय नमः तीव्राय नमः महाभद्राय कुर्यात् कटाक्षं कल्याणि कदम्ब वनवासिनि जय मातंगतनये जय लीलोद्वलच्युते जय संगीत रसिके जय लीला सुखप्रिये जय जननी। या कुन्देन्दु तुषारहार धवला या शुभ्रवस्त्रान्विता या वीणा वरदण्डमण्डितकरा या श्वेतप्रतिभिर् देवै सदा पूजिता सा मां पातु पद्मालया देवी सामं पातु सरस्वती। श्रीकरं शिवशीकरं कृतसुकृतनिकरवशीकरं श्रीकरं शिवशीकरं शुभकरं वरशेखरं श्रीकलोकतिमिरदिवाकरं श्रीकरं शिवशीकरं रागरसरत्नाकरं सरसरसिजारजनीकरं चिन्तयामि सरस्वती चिन्तयामि सरस्वती तव चारु सुस्मितकौमुदीं चिन्तयामि सरस्वती
तव चारु सुस्मितकौमुदीं श्रीकरं शिवशीकरं कृतसुकृतनिकरवशीकरम्